गणेशपुराणं क्रीडाखण्ड पञ्चचत्वारिंशोऽध्यायः। दिवोदासकथा। कीर्तिरुवाच। कथं मुने सर्वदेवाः प्रयातामन्दरं गिरिं शिवेन च कथं त्यक्ता रम्या वाराणसीपुरी। एतन्मे शंसदेवर्षे संशयोऽत्र महान्मुने। मुनिरुवाच। द्वादशाब्दमनावष्टौ नष्टे स्थावरजङ्गमे स्वाहा स्वधा वषट्कारविहीने च धरातले ब्रह्मवाक्यप्रणुन्नैस्तु देवैः सम्प्रार्थितो हरः। महादेव जगन्नाथ करुणालय शङ्कर आधास्य मन्दरगिरिं मरीचिस्तु तपस्यति। अब्दानामयुतं देव वरं दातुं प्रयाहितं। मुनिरुवाच। एवं सम्प्रार्थितो देवैर्महेश करुणालयः सर्वैः सार्धम् अग्निचन्द्रार्यमाधिभिः वरं दातुं स सम्प्राप्त मरीचिं तं महामुनिम्। अस्तिमात्रावशिष्टं च ददर्श स सदाशिवः। तस्मिन् क्षणे नागतश्चेत् स तु प्राणान् समुत्सृजेत्। तदोत्कटेन तपसा प्रीतोऽसौ गिरिजापतिः निजं स्वरूपं दत्त्वा च विमानेन निजं पदम् प्रापयामास सहसा गणैर्वादित्रनिस्वनैः सर्वैर्देवगणैः शम्भोस्तस्थौ गिरिवरे शुभे। दिवोदासस्य नापश्यत् किञ्चिद्रन्ध्रं सदाशिवः देवान् सम्प्रेषयामास द्रष्टुं तद्रन्ध्रमादृतः। यो यो देवो याति काशीं तस्य रन्ध्रं न पश्यति। स्वनाम्ना परिसंस्थाप्य लिङ्गं तत्रैव तस्तिवान्। दिवोदासस्य राज्ये तु सर्वे वर्णा स्वधर्मिणः आश्रमस्था द्विजा सर्वे यथोक्ताचारसंयुताः। गुरुशुश्रूषव शिष्याः स्त्रिय आसन् पतिव्रताः धर्मशीलदानपरा व्रतोपवासतत्पराः। यतयश्च त्रिश्रवणा वृत्तिनो होममौनिनः स्नानं सन्ध्यां जपं होमं स्वाध्यायं देवतार्चनम् आतिथ्यं वैश्वदेवं च स्वयमेव प्रकुर्वते। गृहस्था सर्व एवाष्टौ कर्माणि भक्तितो नघाः अत विवर्धते धर्मो वृष्टिश्चानुत्तमाभवत्। स्वर्गे देवा मुमुदिरे पितरश्च स्वधाभुजः न वन्द्या न च वा पुष्पा विधवा वा मृतप्रजा नावृष्टिर्नातिवृष्टिश्च स्वच्छ
चक्रं न परं तया शुकाश्च शलभानासन् मूषका वा कदाचन एवं च सर्वसस्याणां निष्पत्ति समपद्यत विश्वेश्वरं माधवं च गुण्डिं भैरवमेव च दण्डपाणिं गुहं गङ्गाम् अदृष्ट्वा वा निमज्य वा मणिकर्णीं भवानीं वा यो भुङ्क्ते दण्ड्य एव सः इति डिण्डीरवं नित्यम् अकरोन्नृपसत्तमः न पापलेशस्तत्रासीत् एवं नृपवरे स्थिते विना रन्धं न तद्राज्यं जिघ्रक्षति सदाशिवः वाराणसी वियोगेन परितप्तस्तथोऽभवत् प्रेषयामास विघ्नाय ततोष्टावप्ते भैरवान् उवाच तान् कारयन्तु राज्येऽस्याणीतु किल्बिषम् आधास्येतत् एतस्मात् काशीराज्यं न संशयः जग्मुस्ते त्वरया भद्रे आज्ञां प्राप्य सदाशिवात् दृष्ट्वा वाराणसीं ते तु विश्रान्ता स्नानकर्मणा अदृष्ट्वा तस्य दुरितं काशीवासं प्रचक्रिरे शिवश्चिन्तपरश्चासीत् अनागच्छत्सु तेषु तथा प्रेषयदादित्यान् रन्धं द्रष्टुं नृपस्यः तेऽपि तत्पुण्यमालोक्य स्थिता काश्यामुदान्विता न कार्यं च हरस्यापि न त्याज्येयं पुरीति च ततश्चतुष्षष्टिमिता अप्रेषयत योगिनीः अणुमात्रम् अदृष्ट्वेणो दिवोदासस्य ता अपि स्थिता वाराणसीं प्राप्यं यजन्त्य शिवमव्ययम् ततः सम्प्रेषयामास दुर्गां दुःखविनाशिनीम् अदृष्ट्वा तदघं सापि तस्थौ ग्रामात् बहिः किल ध्यानेनातोषयद्देवं सर्वकामैश्च मानवान् दिक्पालानथ शम्भुश्च प्रेषयामास सत्वरम् गतवाराणसीं ते तु नेक्षेरं तदघं लघु स्वस्वनाम्ना प्रतिष्ठाप्य लिङ्गाणि न्यवसन्मुदा ऋषय प्रेषितपश्चात् उत्सुकेन शिवेनः गतास्ते त्वरया हृष्टाः शिवेनापि प्रणोदिताः गत्वा तीर्थविधिं कृत्वा स्थित्वा वाराणसीमनु आशीर्वादाय गच्छन्तः पश्यन्तस्तस्य चेष्टितम् भक्त्या तान् पूजयामास सर्वान् स धनवस्त्रकैः नान्वगृह्णंस्तद्धनं ते नैनोऽपि ददृशुर्लघु स्वस्वनाम्ना परिस्ताप्य ते पुस्ते परमं तपः ततः सर्वे मारास्तेन प्रेषिता
कार्यसिद्धये तेऽपि नो ददृशुस्तस्य दुष्कर्मं धर्मचारिणः नायाति कोऽपि काश्यास्तु यो य सम्प्रेष्यते मया ततश्चिन्ता परो रुद्रो निश्चयं नाद्य गच्छत मनसा चिन्तयामास कदा द्रक्ष्ये च तां पुरीम् दिवोदासस्य राज्ये च यदा पापं भविष्यति तदैव प्राप्य काशी च नान्यथा च मया क्वचित् विनाडुण्डिं माधवं च सर्वे देवा निरर्थकाः नायान्ति च स्थितास्तत्र काश्यां ध्यानपरायणाः नायान्ति च स्थितास्तत्र काश्यां ध्यानपरायणाः इति श्रीगणेशपुराणे क्रीडाकाण्डे बालचरिते दिवोदासोपाख्याने 45 अध्यायः।